नमस्कारः। छात्राः सांख्यदर्शनस्य योगदर्शनस्य च मूलभूतविषयविवेचनस्य पश्चात् इदानीं वैशेषिकदर्शनमादाय पाठं पठिष्यामो वयम्। दर्शनमिदं सांख्यदर्शनस्य पश्चात् प्राचीनतमं दर्शनमस्ति। अस्य दर्शनस्य प्रतिष्ठा समस्ते विश्वे विदुषां प्रज्ञावतां मध्ये ज्ञातैव अस्ति। महर्षि कणाद प्रणीतस्य अस्य वैशेषिकदर्शनस्य तत्त्वावबोधं करिष्यामो वयम्। अद्यतनीये पाठे महर्षि कणादस्य चिन्तनानुसारं ज्ञानविषये यत्किमपि वैशेषिकं तत्त्वं तद् ज्ञास्यामो वयं समयानुकूलम्। अद्यतनीयाः पठनीयाः विषयाः सन्ति वैशेषिकदर्शनं, महर्षिकणादः, तदनुगामिनो आचार्याः, तदनुसारं तत्त्वज्ञानञ्च। प्रथमं तावत् वैशेषिकदर्शनविषये किमपि जानीमः। सांख्यदर्शनस्य पश्चात् सर्वाधिकप्राचीनदर्शनम् इदं वर्तते। जैनबौद्धयोः प्राचीनम् इदं दर्शनं। न्यायदर्शनादपि प्राचीनं। विशेषनामकपदार्थस्य विवेचनेन वैशेषिकदर्शनम् इति व्यपदिष्टम् इति निश्चितमस्ति। यतोहि विशेषपदार्थस्य चिन्तनत्वादेव अस्य दर्शनस्य नाम वैशेषिकदर्शनमित्यस्ति। छात्राः, वैशेषिकदर्शनं सर्वोपयोगी इत्युच्यते विद्वांसः। यथोक्तं काणादं पाणिनीयञ्च सर्वशास्त्रोपकारकम्। पाणिनीयं शास्त्रमस्ति व्याकरणम् इति भवन्तः जानन्ति एव। काणादं शास्त्रम् अभवत् वैशेषिकदर्शनम्। उभयोः सर्वशास्त्रस्योपकारता स्पष्टम् उक्ता। इदं दर्शनं वस्तुवादात्मकदर्शनं। वस्तूनां भेदमाश्रित्य दर्शनस्यास्य चिन्तनं प्रवर्तते। अत्र शब्दद्वयं भवति, अभिधेयत्वं ज्ञेयत्वं च। अर्थात् वस्तुनि अभिधेयता भवति, ज्ञेयता च भवति। नाम्ना अभिहितं यद्भवति तद्वस्तु अभिधेयं। ज्ञानस्य विषयत्वस्य योग्यता यस्मिन् वर्तते तद् ज्ञेयं। नाम्ना भवेत् वा ज्ञानस्य विषयत्वं व्रजेत् तत् पदार्थनाम्ना अभिधीयते। अस्य दर्शनस्य तत्त्वमीमांसा न्यायदर्शनेन स्वीकृता वर्तते। अतः उभयोर्मध्ये न्यायवैशेषिकयोर्मध्ये एकत्वं भवति। सांख्य सत्कार्यवादस्य विपरीतम् अत्र असत्कार्यवादस्य प्रतिष्ठा भवति। वैशेषिकानुसारम् उत्पत्तिपूर्वं कार्यम् असत् भवति। कार्यस्य स्वकारणे विद्यमानता न भवति। अस्यानुसारं परमाणुरेव जगतः कारणं। परमाणूनां विभिन्न प्रकारेण संयोगादेव भौतिकपदार्थानाम् उत्पत्तिर्भवति। परमाणूनामेव संयोगात् वियोगाच्च तेषाम् उत्पत्तिः विनाशश्च भवति। विनाशस्यार्थो भवति परमाणुसंयोगविभागः। उत्पत्तेश्च अर्थो भवति परमाणूनां संयोगः। इदमेव उत्पत्ति विनाशयोः सूत्रमस्ति अस्मिन् दर्शने। अस्य दर्शनस्य प्रणेता महर्षि कणादः इत्युच्यते, जानन्ति भवन्तः। अस्य महर्षेः नाम कणभुक्, काश्यप, औलूक इत्यादयोपि सन्ति। कृषिक्षेत्रात् यदा कृषकाः अन्नं नीत्वा गृहं यान्ति तदनन्तरं तस्मिन् क्षेत्रे यदवशिष्टं भवति तत् चयनं कृत्वा
जः स्वजीवनं यापयति स्म असौ आसीत् कणादः। अर्थात कणम अत्ति यत् कणम अवशिष्टं तस्य भोजनेनैव जीवनं यापयति स्म। कणम भुङ्क्ते स्म जः सः कणादः। शब्द निर्णयार्थं यथा व्याकरणशास्त्रं वर्तते तथैव पदार्थ निर्णयार्थं वैशेषिक दर्शनमस्ति। अस्य दर्शनस्य यद्यपि आचार्यास्तु बहवः सन्ति, परन्तु तत्र प्रशस्तपादः उदयनः श्रीधरस्य विशिष्टरूपेण गृहीतो वर्तते। अत्र प्रशस्तपादः यः प्रसिद्धः आचार्यः, तेन किं कृतं, महर्षि कणाद विरचित वैशेषिक सूत्रे पदार्थ धर्म संग्रह नामना भाष्यं कृतम्। अनेन भाष्यस्य वैशिष्ट्य बलादेव आचार्य प्रशस्तपादस्य नाम विश्वविश्रुतम् अभवत्। उदयनः अयं प्रसिद्धो मैथिल विद्वान् आसीत्। न्यायदर्शने अस्य वैशिष्ट्यं सर्वसम्मतमस्ति। आचार्य प्रशस्तपाद विरचित पदार्थ धर्म संग्रह भाष्ये किरणावली नामनी टीका अनेनैव उदयनाचार्येण लिखिता। टीकेयं सुप्रसिद्धा वर्तते इति नैयायिकाः अपि जानन्ति, वैशेषिक दर्शने ये विशिष्टाः सन्ति तेपि जानन्ति। आचार्य श्रीधरः अयमपि वैशेषिक दर्शनस्य विशिष्टो विद्वान् वर्तते। पदार्थ धर्म संग्रहे भाष्ये न्यायकंदली नामनी टीका अनेन कृता। अस्य टीकेयं सुप्रसिद्धिं गता विद्वांसां मध्ये। इदानीं पश्यामः यत् अस्य दर्शनस्य विवेच्य विषयः कः। वैशेषिक दर्शनस्य विवेच्य विषयो भवति पदार्थ निरूपणम्, परमाणु कारणवादस्य स्थापना। यतो हि परमाणूनां परस्पर संयोगादेव सृष्टिः जायते, समेषाम् उत्पत्तिर्जायते। अतः तद्ज्ञानमेव मूलतः ज्ञानं भवति। परमाणूनां संयोगादेव सृष्टिः, अभिघटनादेव प्रलयो भवति। अतः परमाणु कारणवादस्य ज्ञानमेव सर्वम्। अत्र पदार्थ विवेचनम् आवश्यकम् अस्ति। पाश्चात्य विद्वान् आसीत् अरस्तु। अरस्तु महोदयानुसारं पदार्थः तर्कशास्त्रस्य विधेयः। कांट महोदयस्य अनुसारं धारणा बुद्धि विकल्प रूप निर्मिति पात्रे यदा वस्तु पतति तदा तदवस्तु ज्ञेयं भवति। अर्थात बुद्धि विकल्प रूपं भवति किमपि पात्रं, तस्मिन् बुद्धि विकल्पयोः यावद् वस्तु निपतति तदा तदवस्तु भवति ज्ञेयम्। हेगल महोदयानुसारं धारणा ज्ञानस्य विकासक्रमस्य विविधाः अवस्थाः भवन्ति। वैशेषिकस्य पदार्थः अन्येभ्यः पृथक् वर्तते। वैशेषिक दर्शने पदार्थो द्विविधो भवति, अभिधेयो ज्ञेयश्च। तत्र ज्ञेय पदार्थानां वस्तूनां वा वर्गीकरणं कृतं वैशेषिक कार्येण। पदार्थः कः? पदार्थ शब्दस्य व्युत्पत्तिलभ्यार्थो भवति पदानाम् अर्थः। अर्थात केनापि शब्देन पदेन संकेतितं यद्वस्तु तत् पदार्थः। अर्थात अभिधेयत्वं पदार्थत्वं। तत्रैव यस्मिन् वस्तुनि ज्ञानस्य विषयता सामर्थ्यं स्यात् तद् ज्ञेयम्। अर्थात वस्तुनः एव द्विविधत्वम्, अभिधेयत्वं ज्ञेयत्वं च। अतएव वस्तुवादी दर्शनमिदं। यतो हि वस्तुनि एव ज्ञेयत्वमस्ति। वैशेषिक सूत्रे षड् भावपदार्थानां परिगणना अस्ति। अभावस्यापि वर्णनमत्र वर्तते। न केवलं भावस्य अपितु अभावस्यापि गणना वर्तते। परन्तु
अभावस्य पदार्थता न स्वीकृता सूत्रकारेण। पाश्चात्कालिक जे आचार्याः अभवन् अस्यैव वैशेषिकदर्शनस्य, तैः अभावस्यापि पदार्थता स्वीकृता। पदार्थो द्विविधः, एकः भावात्मकः, द्वितीयश्च अभावात्मकः। भावात्मक पदार्थाः सन्ति द्रव्य, गुण, कर्म, सामान्य, विशेष, समवायाश्च। जोऽयम् अभावः, अयम् अभावः चतुर्विधो भवति। प्रागभावः, प्रध्वंसाभावः, अन्योन्याभावः, अत्यन्ताभावश्चेति। वैशेषिक सूत्रानुसारं यद् ज्ञानं तदर्थ मेतेषां भावात्मक पदार्थानां अभावात्मक पदार्थानां च सामान्य ज्ञानम् आवश्यकं भवति। प्रथमं तावत् भावात्मक पदार्थेषु प्रथमं द्रव्यं। गुणकर्मणोः आश्रयो भवति द्रव्यं वा स्वकार्यस्य समवायी कारणं भवति द्रव्यं। क्रियागुणवत् समवायी कारणं द्रव्यं। द्रव्यं वस्तुतः स्वरूपतः नित्यं, स्वतन्त्रं, विशेषयुक्तं च भवति। विभुर्भवति, अनुरूपं वा भवति। नित्यद्रव्य निर्मितम् अवयवी द्रव्यम् उत्पत्ति विनाशशीलं भवति। द्रव्यं नवसंख्याकम् अस्ति जड़चेतनयोः सम्मिश्रणेन। वैशेषिक दर्शनं वस्तुवादी वर्तते, जड़वादी वा भौतिकवादी नास्ति। जतो हि यत्र आत्मतत्त्वस्य स्वतन्त्रसत्ता स्वीकृता वर्तते। नवद्रव्याणि सन्ति पृथ्वी, जल, वायु, आकाश, काल, दिक्, आत्मा, मनश्च। पृथ्वी, जल, तेज, वायुः एतेषां मूलरूपं नित्यपरमाणुरूपे भवति। सर्वेषां परमाणूनां पार्थक्यं भवति, अर्थात् परमाणूनां पृथक्ता भवति, न तु एकत्वं। परमाणूनां संयोगादेव, अर्थात् परमाणूनां परस्परं यः संयोगः भवति, यस्मात् संयोगात् सृष्टिर्भवति, तद्विषये वदति यत् परमाणूनां संयोगादेव स्थूल भौतिकपदार्थानाम् उत्पत्तिर्भवति। एतेषां महाभूतानां मूर्तरूपं भवति स्थूलपदार्थः। एतेषु पंचमो महाभूतः आकाशः, परञ्च अयम् आकाशः परमाणुरूपो नास्ति। अयं विभुः व्यापकः, सर्वेषां विशेषो भवति गुणः। आकाशस्य गुणः शब्दः, वायोः स्पर्शः, तेजसः गुणः रूपं, जलस्य रसः, पृथिव्याः गन्धः। एतेषां पञ्चानामपि ग्रहणं मानवानां वा केषामपि पञ्चेन्द्रियैर्भवति इति जानन्ति भवन्तः। यत् शब्दस्य ग्रहणं श्रोत्रेण भवति, स्पर्शस्य त्वचा भवति, रूपस्य चक्षुषा भवति, रसस्य रसनया भवति, गन्धस्य घ्राणेन भवति। आकाशवदेव काल दिक् भवति विभुरूपः, परन्तु व्यवहारे आकाशस्य अकालस्य च खण्डस्य कल्पना विधीयते। यथा कालस्य खण्ड रूपेण भूतकाल, भविष्यकाल, वर्तमानकाल, कालत्रय रूपेण अस्य ज्ञानं भवति। पूर्व, पश्चिम, उत्तर, दक्षिण दिक् इति रूपेण दिशः ज्ञानं भवति। आत्मा ज्ञान गुणाश्रयो भवति। यः आत्मा ज्ञातव्यः स आत्मा ज्ञान गुणाश्रयो भवति। नायमात्मा ज्ञानस्वरूपः इति विशेष रूपेण चिन्त्यं यत् अयमात्मा ज्ञानस्वरूपः न अपितु ज्ञान नामक गुणस्य आश्रयभूतः। आत्मनो अन्येपि सुख दुख इच्छादयो गुणाः भवन्ति। मनः भवति नित्यद्रव्यम् अनुरूपम्। अनुरूपेणापि इदं पंचमहाभूत परमाणुवत् संघात निर्माणं न करोति। यथा
भूतस्थ या पंचमहाभूतानां परमाणु संघात निर्माणं करोति तथैव मनसः यत् अनुरूपत्वं स संघात निर्माणं न करोति। बद्धात्मना मनसः संबंधो भवति येन विषयज्ञानं भवति। अनुरूपत्वात् मनः एकस्मिन् काले एकेनैव इन्द्रियेण वा मनोभावेन संपर्कं साधयति। परमाणोः मनसः आत्मनश्च अनैक्यम् अस्ति। द्वितीयं गुणः। गुणविषये यदि पश्यामः तो गुणः द्रव्यवत् स्वतंत्रो न भवति अपितु द्रव्याश्रितो भवति। गुणस्य गुणः कर्म वा न भवति। अभिधेय ज्ञेयत्वात् गुणस्य पदार्थता भवति। भौतिक मानस गुणयोर ग्रहणं भवत्येव। महर्षि कनादस्यानुसारं 17 गुणाः भवन्ति। आचार्य प्रशस्त पादेन 7 गुणानां योजनं कृतं। तेन रूप रस गंध स्पर्श संख्या इत्यादि 24 गुणाः अभवन्। तथैव गुणवदेव कर्म अपि द्रव्याश्रितं भवति। कर्म मूर्तरूपेण द्रव्ये तिष्ठति। इदं कर्म पंच प्रकारकम्: उत्क्षेपण, अपक्षेपण, आकुंचन, संप्रसारण, गमन रूपाणि। अतः अनन्तरं सामान्यं। सामान्यं किमस्ति? तो नित्यम्, एकम्, अनेकानुगतं भवति। नित्यमेकमनेकानुगतं सामान्यम् इति सामान्य परिभाषा। पृथक पृथक वस्तुषु समवाय रूपेण स्थितं यद् भवति तदेव भवति सामान्यम्। यथा बहुषु मानवेषु मनुष्यत्वं यद् भवति येन मनुष्यत्वेन सर्वे मनुष्याः इत्युच्यन्ते तद् भवति सामान्यम्। सामान्य द्रव्य गुण कर्मसु भवति द्रव्य गुण कर्म वृत्तिः। तदनन्तरं विशेषः। यस्य विशेषस्य कारणात् वैशेषिकस्य चर्चा भवति तद्विषये पश्यामः। जगति दृश्यमान पदार्थः संघातरूपः भौतिकः चेतनः वा पृथक पृथक पदार्थः व्यक्तिरूपः। ते सर्वे पदार्थाः अवयव संस्थानादि भेदेन भिन्नाः भवन्ति। किन्तु यस्मिन् नित्य द्रव्ये भेदकरणं संभवं न भवति तद् भेदाय अर्थात यस्मिन् द्रव्ये भेदकरणस्य स्थितिर्नास्ति तस्य भेदकरणं कथं स्यात् तदर्थं विशेषस्य कल्पना वर्तते। पृथिव्यादीनां परमाणूनां गुणभेदाधारेण भेदः कर्तुं शक्यते, परन्तु पृथिव्याः एकः परमाणुः कथं अपरपरमाणुतो भिन्नः एतदर्थं विशेषस्य कल्पना भवति। अग्रे अस्ति समवायः। अयं समवायः नित्यः अपृथक् संबंधो भवति। संयोगः अनित्यः पृथक् करणीय संबंधो भवति। अतः समवायः पदार्थः संयोगस्य गुणः। यः अभावः वर्तते तो वैशेषिक सूत्रे अभावस्य स्वीकरणमस्ति, परन्तु जानन्ति भवन्तः यत् पदार्थरूपेण तत्र प्राचीनैः स्वीकृतिर्नासीत्, परन्तु पश्चात्कालिकैः आचार्यैः पदार्थरूपेण स्वीकृतिः प्रदत्ता। अयम् अभावः द्विविधः: संसर्गाभावः अन्योन्याभावश्च। संसर्गाभावः त्रिविधः: प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावश्च। एवं प्रकारेण अभावः चतुर्विधः। प्रागभावः यद् भवति उत्पत्तिः पूर्वं कारणे कार्यस्याभावः। यथा घटनिर्माणात् प्राक् घटस्य अभावः आसीत्, अयम् अभावः प्रागभावः कथ्यते। प्रध्वंसाभावः कस्यापि वस्तुनः विनाशस्य पश्चात्
तदवस्तुनः यः अभावः भवति स अभावः प्रध्वंसाभाव इत्युच्यते। यथा भग्ने घटे घटाभावो भवति। तृतीयः अत्यन्ताभावः यस्य त्रैकालिकाभावो भवति तदेव अत्यन्ताभाव इत्युच्यते। यथा ससशृङ्गः आकाशपुष्पम्। आकाशपुष्पं पदेन आकाशस्थितं पुष्पम्। आकाशे कदापि पुष्पदर्शनं न भवति, न भविष्यति, न अभवत्। अतः त्रैकालिकाभावः अत्यन्ताभावः वर्तते। अन्योन्याभावः वस्तुद्वयोर्मध्ये भेदः, अर्थात एकस्मिन् वस्तुनि द्वितीयवस्तुनः अभावः अन्योन्याभावः। यथा घटे पटाभावः, पटे घटाभावः वर्तते। अयि छात्राः, वैशेषिकदर्शनस्य ज्ञानविषयकमतम् अवलोकनस्य पश्चात् इदमेव आसीत् पूर्वं यदुक्तं तदासीत् वैशेषिकदर्शनस्य ज्ञानविषयिनी चर्चा। इदानीं न्यायदर्शनस्य ज्ञानविषयकं यच्चिन्तनं तस्य अवलोकनं करिष्यामः। वैशेषिकन्यायदर्शनयोः समानता वर्तते, अतः न्यायवैशेषिकनाम्ना अस्य व्यपदेशो भवति। वस्तुवादी दर्शनम् एव इदम्। अत्रापि तत्त्वस्य सम्यक् ज्ञानार्थं निरूपणं विधीयते। यद्यपि न्यायदर्शनस्य क्षेत्रविस्तारं विलोक्य समयाधिक्यम् अपेक्षते, परन्तु अत्र सामान्यरूपेण एतेषां विषयाणाम् अवलोकनं करिष्यामः, येन तद्विषयकज्ञानमीमांसायाः सामान्यरूपेण ज्ञानं भवेत्। प्रथमं तावत् न्यायदर्शनं, तस्य आचार्याः, न्यायवैशेषिकयोः समानता, तस्य ज्ञानमीमांसा, आत्ममीमांसा वा। न्यायदर्शनस्यार्थो भवति प्रमाणेन तत्त्वपरीक्षणम्। वस्तुतः तर्कशास्त्रं ज्ञानमीमांसा वा न्यायशास्त्रम् इति। तर्कशास्त्रं प्रमाणशास्त्रं हेतुविद्या, वादविद्या, आन्वीक्षिकी, समीक्षात्मक परीक्षणम् इत्यादि नाम्ना व्यपदिश्यते। अस्य दर्शनस्य वैशिष्ट्यं सर्वे जानन्ति, दर्शनशास्त्रीयाः जे केचन सन्ति। अस्य दर्शनस्य प्रमाणविषयकविचारः सर्वोपरि भवति। अनुमानप्रमाणविषये अस्य वैशिष्ट्यं के न जानन्ति। दर्शनेऽस्मिन् ईश्वरस्य सत्ता स्वीकृता वर्तते। तस्य कारणत्वेन लिखितं यत् कार्ययोजनधृत्यादेः पदात् प्रत्ययतः श्रुतम् इत्यादि एषा कारिका वर्तते, येन ईश्वरस्य सत्ता स्वीकृता इति जानन्ति सर्वे। अस्य दर्शनस्य बहवः आचार्याः अभवन्। प्रायः 1,000 वर्षाणि यावत् अस्य शास्त्रस्य ग्रन्थनिर्माणम् अभवत्। अस्य प्राचीनन्यायदर्शनस्य प्रवर्तक आचार्यो भवति महर्षि गौतमः। अयमेव गौतमः अक्षपाद नाम्ना अपि ज्ञायते। अयमेव न्यायसूत्रस्य कर्ता वर्तते। ततः वात्स्यायनः, अयं वात्स्यायनः न्यायसूत्रस्य न्यायभाष्यं कृतवान्। अस्य भाष्यस्य बलेन वात्स्यायनः सुप्रसिद्धः आचार्यः, उद्योतकरः। अयम् आचार्यः सुप्रसिद्धः आचार्यः न्यायभाष्ये अनेन वार्तिकं लिखितम्। उदयनाचार्यः, अयम् उदयनाचार्यः प्रसिद्धो मैथिलविद्वान्। न्यायशास्त्रे मौलिकग्रन्थस्य प्रणयनं कृतवान्। न्यायकुसुमाञ्जलि आत्मतत्त्वविवेकश्च मौलिकग्रन्थरूपेण वर्तते। आत्मतत्त्वविवेक एव बौद्धधिक्कार नाम्ना अपि व्यपदिश्यते। वाचस्पतिमिश्रः, सर्वतन्त्रस्वतन्त्रो वाचस्पतिमिश्रः मैथिलः सर्वश्रेष्ठ दार्शनिकः आसीत्। उद्योतकरस्य वार्तिके मिश्रमहोदयेन तात्पर्य टीका लिखिता वर्तते। एषा टीका सुप्रसिद्धा वर्तते इति जानन्ति सर्वे। नव्यन्यायस्य न्यायविषये यदि चर्चां कुर्मः तन्नव्यन्यायस्य प्रवर्तकः आचार्यः अभवत् गङ्गेशोपाध्यायः। अयमपि मैथिलपण्डितः। अस्य महोदयस्य युगपरिवर्तनकारिणी कृतिः वर्तते
तत्त्वचिन्तामणिः। अस्य नव्यन्यायस्य परिवर्धकाः आचार्याः बहवः अभवन्, यथा बङ्गप्रान्तीयः वासुदेवसार्वभौमः, दीधितिकारः रघुनाथशिरोमणिः, मथुरानाथः, जगदीशः, गदाधर भट्टाचार्याः इत्यादयः। इदानीं न्यायवैशेषिकयोः साम्यमादाय पश्यामः। न्यायवैशेषिकयोः साम्यमस्ति इति तु निश्चितं। वैशेषिके तत्त्वमीमांसायाः प्राधान्यं, न्याये तर्कशास्त्रस्य ज्ञानमीमांसायाः प्राधान्यमस्ति। वैशेषिके सप्तपदार्थानां परमाणुवादस्य विवरणेन तत्त्वनिरूपणमस्ति। न्याये प्रमाणद्वारा मीमांसनेन च तत्त्वविषयक सम्यग्ज्ञानस्य निरूपणमस्ति। उभयोर्मते अविद्याकारणेन बन्धनं भवति, अतत्त्वज्ञानादेव मोक्षो भवितुमर्हति इति उभयोः सामान्यम्। उभयोरन्तरं यद् वैशेषिकस्य मते सप्तपदार्थाः सन्ति, समेषां वस्तूनाम् एते स्वेव निरूपणं भवति। न्यायदर्शने षोडशपदार्थाः स्वीकृताः सन्ति। वैशेषिके प्रमाणद्वयसत्ता भवति प्रत्यक्षानुमानयोः। न्याये प्रत्यक्ष अनुमान शब्दोपमानाश्चेति चत्वारि प्रमाणानि सन्ति। इदानीं पश्यामः न्यायदर्शनस्य ज्ञानमीमांसा। अस्मिन् दर्शने ज्ञानस्य पर्यायाः सन्ति बुद्धिः, उपलब्धिः, अनुभवः। अर्थात् बुद्धिपदेनैव ज्ञानस्य विषयः, उपलब्धिः पदेन ज्ञानस्य चर्चा, अनुभव इत्यपि ज्ञानस्यैव अपरपर्यायः। अस्य मतेन ज्ञानं ज्ञाता ज्ञेययोः यः सम्बन्धः तदेव ज्ञानं। ज्ञाता ज्ञेययोर्विना ज्ञानस्य उत्पत्तिर्नैव भवितुमर्हति। यदा आत्मा ज्ञाता वा ज्ञेयस्य संपर्के आगच्छति तदा ज्ञाननामकगुणयोः उत्पत्तिर्भवति ज्ञातरि। आत्मा ज्ञानस्याश्रयो भवति। ज्ञानस्य कार्यमस्ति ज्ञेयस्य प्रकाशनम्। उक्तं च अर्थप्रकाशो बुद्धिः। ज्ञेयपदार्थेन ज्ञातरि ज्ञानगुणस्य उत्पत्तिर्भवति, येन ज्ञेयपदार्थः ज्ञेयरूपेण प्रकाशितो भवति। अतः ज्ञेयपदार्थं वा विषयं विना ज्ञानयोः उत्पत्तिर्नैव भवितुमर्हसि, न चा विषया काचिदुपलब्धिः इति सिद्धान्तः। ज्ञानं स्वप्रकाशः नास्ति, अपितु केवलम् अर्थप्रकाशकः। ज्ञानं प्रमेयत्वात् ज्ञानान्तरवेद्यं भवति। ज्ञानमपि ज्ञानान्तरवेद्यं प्रमेयत्वात् पटादिवत् इति उक्तं तस्मिन्नेव दर्शने। ज्ञानप्रकारविषये यदि पश्यामः तो ज्ञानस्य उत्पादको भवति यदि निर्दोषः तर्हि तद्ज्ञानं भवति सम्यग्ज्ञानम्। अर्थात् यस्य ज्ञानस्य उत्पत्तिः निर्दोषकारणेन भवति तद्ज्ञानं सम्यग्ज्ञानं भवति। यदि कदाचित् ज्ञानस्य उत्पादकः दोषयुक्तः भवति तर्हि ज्ञानमपि असम्यक् भवति। इदमेव सम्यक् असम्यक् द्विप्रकारको ज्ञानः। अनुभवः स्मृतिभिन्नज्ञानम् अनुभव इत्युच्यते। अनुभवो द्विविधः, यथार्थः अयथार्थश्च। ज्ञानविषये न्यायदर्शने व्यवसायात्मक ज्ञानम् अनुव्यवसायात्मक ज्ञानम् इति रूपेण द्विविधस्य चर्चा भवति। व्यवसायस्य अर्थ एव भवति ज्ञानं। ज्ञानस्य ज्ञानं यदा भवति तदा भवति अनुव्यवसायात्मकं ज्ञानं। यथा अयं घटः इति घटविषयक यद् ज्ञानं तद् व्यवसायः, परन्तु घटं ज्ञात्वा घटविषयक ज्ञानवान् अहम् इति ज्ञानं यदा भवति तदा अनुव्यवसायात्मक ज्ञानमिति उच्यते। यतो हि अत्र ज्ञानस्यैव ज्ञानं भवति। ज्ञानप्रकारविषये पश्यामः चेत् तो सर्वप्रथमं भवति यथार्थज्ञानम् अयथार्थज्ञानं। यथार्थज्ञानं किमस्ति? तो कस्यापि वस्तुनः तत्स्वरूपेणैव यद् ज्ञानं, यस्मिन् स्वरूपे तद्वस्तु वर्तते तस्मिन् स्वरूपेणैव तद् ज्ञानं भवति, तर्हि यथार्थज्ञानम् इत्युच्यते। तद्वति
तत्प्रकारकोऽयम् अनुभवः यथार्थः इति तर्कसंग्रहे। अस्य ज्ञानस्य प्रमा चतुर्भिः प्रमाणैर्भवति, प्रत्यक्ष अनुमान उपमान शब्दैश्च। अयथार्थज्ञानं किमस्ति? कस्यापि वस्तुनः तस्मिन् स्वरूपे ज्ञानं यस्मिन् स्वरूपे तद्वस्तु नास्ति तत्र अयथार्थज्ञानं भवति। यथोक्तं तदभाववति तत्प्रकारकश्च अयथार्थः। अयथार्थस्य प्रकाशनं भवति संशयरूपेण, विपर्ययेन, तर्क इत्यत्र त्रयः उपायाः सन्ति। न्यायदर्शने आत्ममीमांसा विषये यच्चिन्तितं तदपि सामान्यरूपेण पश्यामः कि तत्र आत्मा ज्ञाता भवति। द्वितीयस्य अयम् आत्मा स्वप्रकाशः न भवति। तृतीयः आत्मनः अनुमानं क्रियते इति वदन्ति प्राचीननैयायिकाः। नवीननैयायिकानां मतेन आत्मनः मानसप्रत्यक्षं भवति, अनुव्यवसायात्मकं ज्ञानम् अत्र स्वीक्रियते। इदानीम् अस्य दर्शनस्य विषये, न्यायवैशेषिकविषये यत्किमपि सामान्यतत्त्वमासीत् तत्तत्त्वमादाय अस्माभिः सामान्यज्ञान विषये चर्चा कृता, अस्माभिः अधीतं किमपि। तो न्यायदर्शनस्य यद्यपि विषयाणां बाहुल्यम् अस्ति, तत्प्रमाणानां विवेचनस्य च बृहदाकारत्वम् अस्ति। अतः सामान्यरूपेण न्यायदर्शनस्य विषयविवेचनम् इदानीं सञ्जातं। न्यायदर्शनस्य ज्ञानविषयकविचारस्यापि मूलरूपेण सामान्यरूपेण पाठनम् इदानीम् अभवत्। अतः पाठोऽयम् अत्रैव समाप्यते। अग्रे यदा अग्रिमे पाठे आगमिष्यामः तदा मीमांसा वेदान्तयोः विषयमादाय किमपि पठिष्यामः। धन्यवादाः।